राहुकवचं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरशिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचं ऋद्धितवस्तुदं यो भक्त्या पठत्य अनुदिनं यतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियं ऋद्धिम् आयुरारोग्यमात्मविजयं च हि तत्प्रसादात् इति श्रीराहुकवचं सम्पूर्णम्।